लक्ष्मी ध्यानश्लोकम्। वन्दे लक्ष्मीं परशिवमयीं शुद्धजाम्बूनदाभ्याम् तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीम् बीजापूरं कनककलशं हेमपद्मं दधानाम् आद्यां शक्तिं सकलजननीं विष्णुवामान्तसंस्थाम्। श्रीमहालक्ष्मी सहस्रनामस्तोत्रम्। हरिः ओम्। नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्य महामते महालक्ष्म्याः महादेव्याः भुक्तिमुक्त्यर्थसिद्धये। गार्ग्य उवाच। सनत्कुमारमासीनं द्वादशादित्यसन्निभम् अपृच्छन्योगिनो भक्त्या योगिनामर्थसिद्धये सर्वलौकिककर्मभ्यो विमुक्तानां हिताय वै भुक्तिमुक्तिप्रदं जप्यमनुब्रूहि दयानिधे। सनत्कुमार भर्गव सर्वज्ञोऽसि विशेषतः आस्तिक्यसिद्धये नॄणां क्षिप्रधर्मार्थसाधनम् खिद्यन्ति मानवाः सर्वे धनाभावेन केवलम् सिद्धन्ति धनिनो नैव देवा धर्मार्थकामदाः दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता केन वा ब्रह्मविद्यापि केन मृत्युविनाशिनी सर्वाणां सारभूतैका विद्यानां केन कीर्तिता प्रत्यक्षसिद्धिदा ब्रह्म तामाचक्ष्वदयानिधे। सनत्कुमार उवाच। साधु वृष्टं महाभागैः सर्वलोकहितैषिभिः महतामेष धर्मश्च नान्येषामिति मे मतिः। ब्रह्म विष्णु महादेव महेन्द्रादिमहात्मभिः सम्प्रोक्तं कथयाम्यद्य लक्ष्मीनाम सहस्रकम् यस्योच्चारणमात्रेण दारिद्र्यान्मुच्यते नरः किं पुनः तज्जपाजापि सर्वेष्टार्थानवाप्नुयात्। अस्य श्रीलक्ष्मी दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्री ब्रह्म विष्णु महादेव महेन्द्रादि महात्मानो महर्षयः अनुष्टुप् छन्दः श्री महाविष्णु महाशक्तिर्महालक्ष्मी परा देवता श्री महालक्ष्मी प्रसादद्वारा सर्वेष्टार्थसिद्ध्यर्थे जपे विनियोगः। ध्यानम् पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशम्। पूर्णेन्दुबिम्बवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताभ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतीं सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयाम् दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। हरिः ओम्। नित्यागतानन्त नित्यानन्दिनी जनरञ्जिनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमा शक्तिर्मातृका बीजरूपिणी। नित्यानन्दा नित्यबोधानादिनी जनमोदिनी। सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी। त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा। वाग्देवी च महारात्रि कालरात्रिस्त्रिलोचना। भद्रकाली कराली च महागौरी तिलोत्तमा। काली करालवक्त्रान्त कामाक्षी कामदा शुभा। भद्रकाली कराली च महागौरी तिलोत्तमा। काली करालवक्त्रान्त कामाक्षी कामदा शुभा। चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी। त्रैलोक्यजननी देवी त्रैलोक्यविजयोत्तमा। चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी। त्रैलोक्यजननी देवी त्रैलोक्यविजयोत्तमा। सिद्धिलक्ष्मीः क्रियालक्ष्मीर्मोक्षलक्ष्मीर्प्रसादिनी। उमा भगवती दुर्गा चान्द्री दाक्षायणी शिखा। प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया। पार्वती परमा देवी ब्रह्मविद्या प्रदायिनी। अरूपा बहुरूपा च विरूपा विश्वरूपिणी। पञ्चभूतात्मिका वाणी परमात्मात्मिका परा। कालिमा पञ्चिका वाग्मी हविः प्रत्यधिदेवता। देवमाता सुरेशाना वेदगर्भाम्बिका धृतिः। सङ्ख्या जातिः क्रिया शक्तिः प्रकृतिर्मोहिनी मही। यज्ञविद्या महाविद्या गुह्यविद्या विभावरी। ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा। दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी। सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी। अकारादिक्षकारान्तमातृका सप्तमातृका। गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका। शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता। गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका। शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता। सेव्य दुर्गा कुबेराक्षी करवीरनिवासिनी। जया च विजया चैव जयन्ती चापराजिता। कुब्जिका कालिका शस्त्री वीणा पुस्तकधारिणी। सर्वज्ञशक्तिः श्रीशक्तिः ब्रह्म विष्णु शिवात्मिका। गिडा पिङ्गलिका मध्ये मृणाली तन्तुरूपिणी। यज्ञेशानी प्रथा दीक्षा दक्षिणा सर्वमोहिनी। अष्टाङ्गयोगिनी देवी निर्बीजध्यानगोचरा। सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी। वेदशास्त्रप्रमा देवी षडङ्गादिपदक्रमा। शिवा धात्री शुभानन्दयज्ञकर्मस्वरूपिणी। व्रतिनी मेनका देवी ब्रह्माणि ब्रह्मचारिणी। एकाक्षरा परा तारा भवबन्धविनाशिनी। विश्वम्भराधराधारा निराधाराधिकस्वरा। राका कुहूरमावास्या पूर्णिमानुमति द्युतिः। सिनीवाली शिवावश्या वैश्वदेवी पिशङ्गिला। पिप्पला च विशालाक्षी रक्षोऽग्नि वृष्टिकारिणी। दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी। शारदा शरसन्धात्री सर्वशस्त्रस्वरूपिणी। युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी अयुद्धा युद्धरूपा च शान्ता शान्तस्वरूपिणी गङ्गा सरस्वती वेणी यमुना नर्मदा पगा समुद्रवसना वासा ब्रह्माण्ड श्रोणिमेखला गङ्गा सरस्वती वेणी यमुना नर्मदा पगा समुद्रवसना वासा ब्रह्माण्ड श्रोणिमेखला पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा रक्ता कृष्णा सिता पीता सर्ववर्णानिरीश्वरी कालिका चक्रिका देवी सत्या तु वटुका स्थिता तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी विश्वम्भराधरा कर्त्री गणार्गणविभञ्जनी सन्ध्या रात्रिर्दिवा ज्योत्स्ना कला काष्ठा निमेषिका उर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी कपिला केलिका शोका मल्लिका वनमालिका देविका नन्दिका शान्ता भञ्जिका भयभञ्जिका कौशिकी वैदिकी देवी गौरी रूपाधिकातिभाः दिग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा श्रीसौम्यलक्षणातीत दुर्गा सूत्रप्रबोधिका श्रद्धा मेधा कृतिः प्रज्ञा धारणा कान्तिरेव च श्रुतिस्मृतिर्धृतिर्धन्या भूतिरिष्टिर्मनीषिणी विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी माहेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी अवस्थात्रय निर्मुक्ता गुणत्रय विवर्जिता ईषणत्रय निर्मुक्ता सर्वरोगविवर्जिता योगिध्यानान्तगम्या च योगध्यानपरायणा त्रयी शिखा विशेषज्ञा वेदान्तज्ञानरूपिणी भारती कमला भाषा पद्मा पद्मावती कृतिः गौतमी गोमती गौरी ईशाना हंसवाहिनी नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा चित्रघण्टा सुनन्दा श्रीर्मानवी मनुसम्भवा संविनीक्षोभिणी मारी ब्राह्मिणी शत्रुमारिणी मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी देवदुर्गा महादुर्गा स्वप्नदुर्गाष्टभैरवी सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी बिन्दुनादकलातीत बिन्दुनादकलात्मिका दशवायुजयाकारा कला षोडश संयुता काश्यपी कमला देवी नादचक्रनिवासिनी मृडाधारा स्थिरा गुह्या देविका चक्ररूपिणी अविद्या शार्वरी भुञ्जा जम्भासुरनिबर्हिणी श्रीकाया श्रीकला शुभ्रा कर्म निर्मूलकारिणी आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा श्रुतिर्ब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी मृतसञ्जीविनी मैत्री कामिनी कामवर्जिता निर्वाणमार्गदा देवी हंसिनी काशिका क्षमा सपर्या गुणिनी भिन्ना निर्गुणा खण्डिता शुभा स्वामिनी वेदिनी शक्या शाम्भवी चक्रधारिणी। दण्डिनी मुण्डिनी व्याघ्री शिखिनी सोमसंहतिः। चिन्तामणिः चिदानन्दा पञ्चबाणप्रबोधिनी। बाणश्रेणिः सहस्राक्षी सहस्रभुजपादुका। सन्ध्या बलिस्त्रिसन्ध्याख्या ब्रह्माण्डमणिभूषणा। वासवी वारुणी सेना कुळिका मन्त्ररञ्जनी। जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा। मन्त्रब्राह्मणविद्यार्था नादरूपा हविष्मती। आथर्वणी श्रुतिः शून्या कल्पना वर्जिता सती। सत्ता जातिः प्रमामेया प्रमितिः प्राणदा गतिः। अपर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी। त्रैलोक्यमोहिनी विद्या सर्वभर्तृक्षराक्षरा। हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी। कैवल्यपदवीरेखा सूर्यमण्डलसंस्थिता। हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी। कैवल्यपदवीरेखा सूर्यमण्डलसंस्थिता। सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता। वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता। सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता। वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता। चक्रिका चक्रमध्यस्था चक्रमार्गप्रवर्तिनी। कोकिलाकुलचक्रेशा पक्षतिः पङ्क्तिपावनी। सर्वसिद्धान्तमार्गस्था षड्वर्णा वरवर्जिता। शतरुद्रहरा हन्त्री सर्वसंहारकारिणी। पुरुषा पौरुषी तुष्टिः सर्वतन्त्रप्रसूतिका। अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी। भार्गवी याजुषी विद्या सर्वोपनिषदा स्थिता। व्योमकेशाखिलप्राणा पञ्चकोशविलक्षणा। पञ्चकोशात्मिका प्रत्यक् पञ्चब्रह्मात्मिका शिवा। जगज्जरा जनित्री च पञ्चकर्म प्रसूतिका। वाग्देव्याभरणाकारा सर्वकाम्यस्थिता स्थितिः। 18 चतुष्षष्टिपीठिका विद्यया युता। कालिका कर्षण श्यामा यक्षिणी किन्नरेश्वरी। केतकी मल्लिका शोका वाराही धरणी ध्रुवा। नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी। अन्तर्बला स्थिरा लक्ष्मीर्जरा मरणनाशिनी। श्रीरञ्जिता महाकाया सोमसूर्याग्निलोचना। अदितिर्देव माता च अष्टपुत्राष्टयोगिनी। अष्टप्रकृतिरष्टाष्टविभ्राजद्विकृताकृतिः। दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी। ख्यातिजा भार्गवी देवी देवयोनिस्तपस्विनी। शाकम्भरी महाशोणा गरुडोपरि संस्थिता। सिंहगा व्याघ्रगा देवी वायुगा च महाद्रिगा। अकारादिक्षकारान्त सर्वविद्यादिदेवता। मन्त्रव्याख्यान निपुणा ज्योतिषशास्त्रैकलोचना। इडा पिङ्गलिका मध्य सुषुम्ना ग्रन्थिभेदिनी। कालचक्राश्रयोपेता कालचक्रस्वरूपिणी। वैशारदी मतिश्रेष्ठा वरिष्ठा सर्वदीपिका। वैनायकी वरारोहा श्रोणिवेला बहिर्वळिः। जम्भिनी जृम्भिणी जृम्भकारिणी गणकारिका। शरणी चक्रिकानन्ता सर्वव्याधिचिकित्सका। देवकी देवसङ्काशा वारिधिः करुणाकरा। शर्वरी सर्वसम्पन्ना सर्वपापप्रभञ्जिनी। एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा। अर्धमात्रा परा सूक्ष्मा सूक्ष्मार्थार्थपरा परा। एकवीरा विशेषाख्या षष्ठी देवी मनस्विनी। नैष्कर्म्या निष्कला लोका ज्ञानकर्माधिका गुणा। बन्धुरानन्दसन्दोहा व्योमकारा निरूपिता। गद्यपद्यात्मिका वाणी सर्वालङ्कारसंयुता। साधुबन्धपदन्यासा सर्वौका घटिकावलिः। षट्कर्मी कर्कशाकारा सर्वकर्मविवर्जिता। आदित्यवर्णवर्णा च कामिनी वररूपिणी। ब्रह्माणि ब्रह्मसन्तान वेदवागीश्वरी शिवा। पुराणन्यायमीमांसा धर्मशास्त्रागमश्रुता। सत्यो वेदवती सर्वा हंसी विद्यादिदेवता। विश्वेश्वरी जगद्धात्री विश्वनिर्माणकारिणी। वैदिकी वेदरूपा च कालिका कालरूपिणी। नारायणी महादेवी सर्वतत्त्वप्रवर्तिनी। हिरण्यवर्णरूपा च हिरण्यपदसम्भवा। कैवल्यपदवी पुण्या कैवल्यज्ञानलक्ष्मिका। ब्रह्मसम्पत्तिरूपा च ब्रह्मसम्पत्तिकारिणी। वारुणी वारुणाराध्या सर्वकर्मप्रवर्तिनी। एकाक्षरपरायुक्ता सर्वदारिद्र्यभञ्जिनी। पाशाङ्कुशान्विता दिव्या वीणा व्याख्याक्षसूत्रभृत्। एकमूर्तिस्त्रयी मूर्तिर्मधुकैटभभञ्जनी। साङ्ख्या साङ्ख्यावती ज्वाला ज्वलन्ती कामरूपिणी। जागृति सर्वसम्पत्ति सुषुप्ता स्वेष्टदायिनी। कपालिनी महादंष्ट्रा भ्रुकुटी कुटिलाननी। सर्वावासा सुवासा च बृहत्सृष्टिश्च शक्वरी। छन्दो गणप्रतिष्ठा च कल्माषी करुणात्मिका। चक्षुष्मती महाघोषा खड्गचर्मधरा शनिः। शिल्पवैचित्र्यविद्योता सर्वतो भद्रवासिनी। अचिन्त्यलक्षणाकारा सूत्रभाष्यनिबन्धना। सर्ववेदार्थसम्पत्तिः सर्वशास्त्रार्थमातृका। अकारादिक्षकारान्त सर्ववर्णकृतस्थला। सर्वलक्ष्मी सदानन्दा सारविद्या सदाशिवा। अकारादिक्षकारान्त सर्ववर्णकृतस्थला। सर्वलक्ष्मी सदानन्दा सारविद्या सदाशिवा। सर्वज्ञा सर्वशक्तिश्च खेचरी रूपगोच्छ्रिता। अणिमादिगुणोपेता पराकाष्ठा परागतिः। हंसयुक्ता विमानस्था हंसारूढा शशिप्रभा। भवानी वासना शक्तिराकृतिः साखिलाखिला। तन्त्रहेतुर्विचित्राङ्गी व्योमगङ्गा विनोदिनी। वर्षा च वार्षिका चैव ऋग्यजुस्सामरूपिणी। महानदी नदी पुण्या गण्यपुण्यगुणक्रिया। समाधिगतलभ्यार्था श्रोतव्या स्वप्रिया घृणा। नामाक्षरपरा देवी उपसर्गनखाञ्चिता। निपातोरुद्वया जङ्गा मातृका मन्त्ररूपिणी। आसीना च शयाना च तिष्ठन्ति भुवनाधिका। लक्ष्यलक्षणयोगाढ्या ताद्रूप्यगणनाकृतिः। सैकरूपा नैकरूपा सेन्दुरूपा गणाकृतिः। समासतद्धिताकार विभक्तिवचनात्मिका। स्वाहाकारा स्वधाकारा श्रीपत्यर्धाङ्गसङ्गिनी। गम्भीरा गहना गुह्या योनिलिङ्गार्थधारिणी। शेषवासुकि संसेव्या चपला वरवर्णिनी। कारुण्याकार सम्पत्तिः कीलकृन्मन्त्रकीलिका। शक्तिबीजात्मिका सर्वमन्त्रेष्टाक्षयकामना। आग्नेयी पार्थिवा आप्या वायव्या व्योमकेतना। सत्यज्ञानात्मिकानन्दा ब्राह्मी ब्रह्म सनातनी। अविद्या वासना माया प्रकृतिः सर्वमोहिनी। शक्तिधारण शक्तिश्च चिदचिच्छक्तियोगिनी। वक्त्रारुणा महामाया मरीचिर्मदमर्दिनी। विराट् स्वाहा स्वधा शुद्धा निरुपास्ति सुभक्तिगा। निरूपिता द्वया विद्या नित्या नित्यस्वरूपिणे। वैराजमार्गसञ्चारा सर्वसत्पथदर्शिनी। जालन्धरी मृढानी च भवानी भवभञ्जनी। त्रैकालिका ज्ञानतन्तुस्त्रिकालज्ञानदायिनी। नादातीता स्मृतिः प्रज्ञा धात्री रूपा त्रिपुष्करा। पराजिता विधानज्ञा विशेषितगुणात्मिका। हिरण्यकेशिनी हेम ब्रह्मसूत्रविचक्षणा। असङ्ख्येय परार्थान्तस्वर व्यञ्जनवैखरी। मधुजिह्वा मधुमती मधुमासोदया मधुः। असङ्ख्येय परार्थान्तस्वर व्यञ्जनवैखरी। मधुजिह्वा मधुमती मधुमासोदया मधुः। माधवी च महाभागा मेघगम्भीरनिस्वना। ब्रह्म विष्णु महेशादिज्ञातव्यार्थविशेषगा। माधवी च महाभागा मेघगम्भीरनिस्वना। ब्रह्म विष्णु महेशादिज्ञातव्यार्थविशेषगा। नाभौ वह्निशिखाकारा ललाटे चन्द्रसन्निभा। भ्रूमध्ये भास्कराकारा सर्वताराकृतिः हृदि। कृत्तिकादिभरण्यन्त नक्षत्रेष्टर्चितोदया। ग्रहविद्यात्मिका ज्योतिर्ज्योतिर्विन्मति जीविका। ब्रह्माण्डगर्भिणी बाला सप्तावरणदेवता। वैराजोत्तम साम्राज्या कुमारकुशलोदया। पगला भ्रमराम्बा च शिवदूती शिवात्मिका। मेरुविन्द्यादिसंस्थाना काश्मीरपुरवासिनी। योगनिद्रा महानिद्रा विनिद्रा राक्षसाश्रिता। सुवर्णदा महागङ्गा पञ्चाख्या पञ्चसंहतिः। सुप्रजाता सुवीर्या च सुपोषा सुपतिः शिवा। सुगृहा रक्तबीजान्ता हतकन्दर्पजीविका। समुद्रव्योम मध्यस्था व्योमबिन्दुसमाश्रया। सौभाग्यरसजीवा तु सारा सारविवेकधृत् त्रिवल्यादिसुपुष्टाङ्गा भारती भरताश्रिता नादब्रह्ममयी विद्या ज्ञानब्रह्ममयी परा ब्रह्मनाडी निरुक्तिश्च ब्रह्मकैवल्यसाधना कालकेयमहोदारवीर्यविक्रमरूपिणी बडवाग्निशिखावक्त्रा महाकबलतर्पणा महाभूता महादर्पा महासारा महाक्रतुः पञ्चभूता महाग्रासा पञ्चभूतादिदेवता सर्वप्रमाणसम्पत्तिः सर्वरोगप्रतिक्रिया पञ्चभूता महाग्रासा पञ्चभूतादिदेवता सर्वप्रमाणसम्पत्तिः सर्वरोगप्रतिक्रिया ब्रह्माण्डान्तर्बहिर्व्याप्ता विष्णुवक्षो विभूषणी शाङ्करी विधिवक्त्रस्था प्रवरावरहेतुकी हेममाला शिखामाला त्रिशिखा पञ्चलोचना सर्वागम सदाचारा मर्यादा यातु भञ्जनी पुण्यश्लोकप्रबन्धाढ्या सर्वान्तर्यामिरूपिणी सामगानसमाराध्या श्रोतृकर्णरसायना जीवमोक्षैकजीवातुर्भद्रोदारविलोकना तटत्कोटलसत्कान्तिस्तरुणी हरिसुन्दरी मीननेत्रा वरेन्द्राक्षी विशालाक्षी सुमङ्गला सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता मीननेत्रा वरेन्द्राक्षी विशालाक्षी सुमङ्गला सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता देहहृद्दीपिका दीप्तिर्जिह्वा पापप्रणाशिनी।